स्थूलशरीरं किम्? स्थूलशरीरं किम्? It's the next question, na? पंचीकृत पंचमहाभूतैः कृतम् पंचीकृत पंचमहाभूतैः कृतम् सत् पंचीकृत पंचमहाभूतैः कृतं सत् पंचीकृत पंचमहाभूतैः कृतं सत् कर्मजन्यम् सुखदुःखादिभोगायतनं शरीरम् सुखदुःखादिभोगायतनं शरीरम् अस्ति जायते वर्धते विपरिणमते अपक्षीयते विनश्यतीति षड्विकारवदेतत् स्थूलशरीरम् स्थूलशरीरं किम्? पंचीकृत पंचमहाभूतैः कृतं सद् कर्मजन्यम् सुखदुःखादिभोगायतनं शरीरम् अस्ति जायते वर्धते विपरिणमते अपक्षीयते विनश्यतीति षड्विकारवत् एतत् स्थूलशरीरम्